नमो नमः। शास्त्र द्वितीय वर्षीय छात्राः ये वर्तन्ते तेषां कृते अद्य कश्चन पाठः पाठ्यते। शास्त्री द्वितीय वर्षीय छात्राणां भ्वादि प्रकरणं पंचम पत्र रूपेण निर्धारितमस्ति। तत्र आदौ मंगलाचरणं पाठ्यते। कथम आदौ मंगलाचरणं भवति? तत्र नियमः वर्तते, समाप्तिकामो मंगलमाचरेत्। समाप्ते यदि इच्छा वर्तते यत् अस्माकं यत् कार्यं तस्य कार्यस्य सम्यक् समाप्तिर्भवेत्, इष्टसिद्धिर्भवेत्, तदर्थं मंगलाचरणम् आवश्यकं भवति। महाभाष्यकारोऽपि वदति, वृद्धिरादैच इति सूत्रे मंगलादीनि मंगलमध्यानि मंगलान्तानि च शास्त्राणि प्रथन्ते वीरपुरुषाणि आयुष्मत्पुरुषाणि अध्येतारश्च वृद्धियुक्ता यथा स्युः इति। एतदर्थं ग्रन्थादौ मंगलं कर्तव्यं भवति, ग्रन्थमध्ये मंगलं कर्तव्यं भवति। वैयाकरण सिद्धांत कौमुद्याः आदौ मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरण सिद्धांत कौमुदीयं विरच्यते इति आदौ मंगलाचरणं कृतमस्ति। इदानीं मध्ये मंगलाचरणं क्रियते भट्टोजिदीक्षितेन। तद्धि मंगलाचरणं वर्तते। श्रौत्रारहन्ति चणैर्गुण्यैर्महर्षिभिर्हरदिवं त्वष्टुयमानोऽप्यगुणो विभुर्विजयते तराम। पूर्वार्धे कथितास्तुर्यः पंचमाध्यायवर्तिनः प्रत्ययाः अथ कथ्यन्ते तृतीयाध्यायगोचराः। श्रौत्रारहन्ति चणैः, श्रौतं च आरहन्ति च इति श्रौत्रारहन्त्यौ ताभ्यां वित्ताः इति श्रौत्रारहन्ति चणाः तैः श्रौत्रारहन्ति चणैः। श्रौत्र शब्दः कथं निष्पद्यते? श्रौत्र शब्दः वेदाध्येता श्रोत्रियः। यः वेदस्य अध्येता भवति सः श्रोत्रियो भवति। वेदाध्येता श्रोत्रियः। छन्दः शब्दात् श्रोत्रियश्छन्दो अधीते इत्यनेन श्रोत्रिय छन्दः शब्दात् घन प्रत्यये कृते सति प्रकृतेः अर्थात् छन्दः शब्दस्य श्रोत्रादेशे कृते सति घकारस्य स्थाने आयनेनीय फडखचगां प्रत्ययादीनाम् इत्यनेन यादेशे कृते सति श्रोत्रिय शब्दः निष्पद्यते। श्रोत्रिय शब्दः निष्पन्नो भवति। श्रोत्रिय शब्दस्य अर्थः वर्तते वेदाध्येता। ज वेदस्य अध्येता भवति स श्रोत्रियो भवति। वेदाध्येता श्रोत्रियः। श्रोत्रियस्य भावः इति विग्रहे कृते सति श्रोत्रिय शब्दात् अणप्रत्यये कृते सति प्रत्यय कृते सति श्रोत्रिय अण श्रोत्रियस्य यलोपश्च इति इत्यनेन श्रोत्रियस्य यलोपश्च इत्यनेन अणप्रत्ययो भवति श्रोत्रिय शब्दात्। श्रोत्रिय अण औ यलोपश्च भवति तेनैव वचनेन यलोपः भवति। किं भवति? श्रोत्रिय अण इत्यत्रकारस्य संज्ञा भवति, लोपश्च भवति। श्रोत्रिय यकारस्य लोपो भवति।
अनेनैव वचनेन श्रोत्रियस्य लोपश्च इत्यनेन भावे अर्थे अण प्रत्ययः तथा च भावार्थकः अयं प्रत्ययः श्रोत्रियस्य भावः इति अर्थे अण प्रत्ययो भवति। यकारस्य लोपे यकार अकारयोः लोपो भवति। य इति श्रोत्रियस्य लोपश्च इत्यत्र य इति संघातग्रहणं वर्तते, अर्थात संघातस्य लोपो भवति। तर्हि का स्थिति, कीदृशी स्थिति? तर्हि श्रोत्री यकार लोपः श्रोत्री अ इत्यवस्थायां भवसंज्ञा भम इत्यनेन भवसंज्ञा यस्येति च इत्यनेन इकारस्य लोपे कृते सति तथा च तद्धिते स्वचामादे तद्धिते स्वचामादे इत्यनेन आदिवृद्धौ सत्यां श्रौत्र शब्दः निष्पद्यते। श्रोत्रियस्य भावः श्रौत्रम्। तथा च अर्ह शब्दात् सत्री प्रत्यय अर्ह प्रशंसायाम् इति धातु वर्तते, तस्मात् धातु सत्री प्रत्ययः। तर्हि अर्हतो भावः इति विग्रहे कृते सति अर्हतो नुम च इत्यनेन से प्रत्ययः और नुमागमे कृते सति अर्हतो भावः इति विग्रहे कृते सति जतो हि लिंगम लोकाश्रयं भवति। लिंगम लोकाश्रयं लोकाश्रयत्वात् लिंगस्य तर्हि स्थित्वं भवति। अर्हतो भावः इति विग्रहे कृते सति यद् रूपं निष्पद्यते आर्हन्ति इति रूपं निष्पद्यते, अयम् आर्हन्ति शब्दः स्त्रीलिंगे भवति। लोकात् लोकाश्रयत्वात् स्थित्वं लोकात्। तर्हि नुमागमो भी भवति। अर्हतः प्रकृते नुमागमो भी भवति। तर्हि अर्ह प्रशंसार्थक अर्ह धातो सत्री प्रत्यय कृते सति अर्हत इति रूपम्, अर्हतो भाव इति विग्रहे कृते सति भावार्थकः से प्रत्ययः अर्हतो नुम च इत्यनेन से प्रत्ययो भवति। से इत्यत्र यकारः अवशिष्यते। अर्हत य नुमागमे अनेनैव अर्हतो नुम च अनेनैव से प्रत्ययो भी भवति, अनेनैव अर्हत शब्दस्य नुमागमो भी भवति। तर्हि नुमागमे कृते सति आदिवृद्धौ च सत्यां सिद्ध से प्रत्ययः सिद्ध अस्ति, अतः सिद्ध्वात् सिद्ध गौरादिभ्यश्च सूत्रेण ङीस प्रत्ययो भवति। ङीस् इत्यत्र इकारः अवशिष्यते। तर्हि आर्हन्त य इ इत्यवस्थायां हलस्तथितस्य सूत्रेण यकारस्य लोपो भवति, तेन आर्हन्ति इति रूपं सिद्धं भवति। श्रोत्रिय शब्दात् छन्दः शब्दात् घन प्रत्यय कृते सति श्रोत्रिय शब्दः निष्पद्यते और श्रोत्रियस्य भावः इति विग्रहे कृते सति श्रोत्रियस्य यलोपस्य इत्यनेन अणिप्रत्यये श्रौत्रम् इति रूपं निष्पद्यते। एवमेव सति प्रत्यय अर्ह धातु सति प्रत्यय कृते सति अर्हतो भावः इति विग्रहे कृते सति अर्हतो नुम च इत्यनेन से प्रत्यये आर्हन्ति इति रूपं सिद्धं भवति। तर्हि श्रौतं च आर्हन्ति च इति श्रौत्रार्हन्ति श्रौत्रार्हन्त्यौ क्षमतां श्रौत्रार्हन्त्यौ ताभ्यां वित्ताः इति श्रौत्रार्हन्ति चणाः एकं सूत्रमस्ति, तेन वित्तश्चुञ्चुप् चणपौ इत्यनेन चणप्रत्ययो भवति। तर्हि श्रौत्रार्हन्ति चणाः तैः श्रौत्रार्हन्ति चणैः। श्रौत्रार्हन्ति चणैः इत्यस्य कः अर्थः? श्रौत्रार्हन्ति चणैः इत्यस्य अर्थो वर्तते वेदाधृत्वेन श्रौत्र इति शब्दस्य अर्थो भवति वेदाधृत्वेन तथा च अर्हन्ति इत्यस्य अर्थो भवति वेद विहित कर्मयोग्यतया। तर्हि वेदाधृत
सौत्रार्हन्ति चण इत्यस्य कः अर्थः? तर्हि वेदाधृत्वेन वेदविहितकर्मयोग्यतया च प्रसिद्धैः सौत्रार्हन्ति चणैः वेदाधृत्वेन वेदविहितकर्मयोग्यतया प्रसिद्धैः इति यद् वर्तते तच्च विशेषणमस्ति महर्षिभिः इत्यस्य। सौत्रार्हन्ति चणैः महर्षिभिः यत् अतितपस्विनः वर्तन्ते तैः अतितपस्विभिः महर्षिभिः इत्यस्य अर्थः अतितपस्विभिः ये अत्यंत तपस्विनः वर्तन्ते तैः ते महर्षयः कीदृशाः सन्ति? ते अतितपस्विनः कीदृशाः सन्ति? तर्हि वेदस्य अध्येतारः वर्तन्ते तथा च वेदविहित यत् कर्म वर्तते तस्मिन् कर्मणि कुशलाः अपि ते ऋषयः वर्तन्ते। अतः सौत्रार्हन्ति चणैः महर्षिभिः सौत्रार्हन्ति चणैः अगुण्यैः गुण्यैः गुणयुक्तैः गुण्यैः इत्यपि महर्षिभिः इत्यस्य विशेषणं। तर्हि सौत्रार्हन्ति चणैः गुण्यैः महर्षिभिः अतितपस्विभिः सौत्रार्हन्ति चणैः गुण्यैः महर्षिभिः। अहर्दिवम् अहश्च दिवा च इति विग्रहे कृते सति विचतुर इति लम्बायमानं सूत्रमस्ति। तेन सूत्रेण अहर्दिवम् इति निष्पद्यते। अहर्दिवम् प्रतिदिनम् इत्यर्थः। दिनं दिनं प्रतिदिनम् इत्यर्थः। प्रतिदिनं सौत्रार्हन्ति चणैः गुण्यैः महर्षिभिः अहर्दिवम् त्वष्टूयमानोऽपि इति सारच प्रत्ययान्तः शब्दः अस्ति। स्तूय धातोः एकाचो हलादे क्रिया संविहारे यङन्त त्वष्टूय धातु यङ प्रत्यय कृते सति त्वष्टूय रूपं सिद्धं भवति। यङन्त त्वष्टूय धातोः सारच प्रत्यय कृते सति त्वष्टूयमानः इत्यस्य को अर्थः? पुनः पुनः स्तूयमानः भृशं स्तूयमानः। तर्हि भृशं स्तूयमानः विभुः सर्वव्यापकः यः परमेश्वरः वर्तते। सर्वव्यापकः परमेश्वरः अगुणः अर्थात् यः निर्गुणः वर्तते। अविद्यमानः गुणः यस्य नैव अर्थानां वाच्यो वाच्योत्तरपदलोपः इत्यनेन अत्र बहुव्रीहि समासः। तर्हि अगुणः अर्थात् निर्गुणः विभुः सर्वव्यापकः यः परमेश्वरः स परमेश्वरः विजयतेतराम् मने अतिशयेन विजयते इति विजयतेतराम्। अतिशयेन विजयते इति विग्रहे कृते सति तिङन्त विजयते धातोः वि उपसर्गपूर्वक जी धातोः यद्यपि जी धातु परस्मैपदी अस्ति तथापि वि पराभ्यां जे इत्यनेन इति सूत्रेण आत्मनेपदं भवति। तर्हि विजयते इति रूपम् और विजयते इति तिङन्तात् तिङश्च इति सूत्रेण तरप प्रत्ययो भवति। तरप प्रत्यय कृते सति तथा च स्वार्थे आम प्रत्ययो अपि भवति। किमेतत् इत्यादि सूत्रमस्ति। तेन आम प्रत्ययो भवति तेन स्वार्थे आम प्रत्ययः तेन किं भवति? विजयतेतराम् इति रूपं भवति। तो विजयतेतराम् इत्यस्य अर्थः वर्तते अतिशयेन विजयते। अगुणः सर्वव्यापकः परमेश्वरः वर्तते स अतिशयेन विजयते अत्यंत विजयी वर्तते इति भावः। तर्हि सौत्रार्हन्ति चणैः गुण्यैः महर्षिभिः अत्यंत तपस्विभिः अहर्दिवं प्रतिदिनं त्वष्टूयमानोऽपि भृशं स्तूयमानोऽपि अगुणः विभुः सर्वव्यापकः परमेश्वरः अतिशयेन विजयते। अर्थात् स एव सर्वव्यापकः परमेश्वरः सर्वत्र विराजते सर्वस्मिन्नपि प्राणिनि तदेव ब्रह्म विद्यते इति भावः। अनेन ब्रह्मणः सर्वव्यापकस्य
परमेश्वरस्य स्मरणं जातं तेन मंगलं भवति, तेन मंगलं जायते। अतः मंगलेन किं भवति? मंगलेन इष्टसिद्धिर्भवति। अतः भट्टोजि दीक्षितेन मध्ये इदं मंगलाचरणम् आचरितम्। अपरञ्च मंगलाचरणमस्ति पूर्वार्धे कथितास्तुर्य पंचमाध्यायवर्तिनः प्रत्ययात् कथ्यन्ते तृतीयाध्याय गोचरा। पूर्वार्धे इदानीम् उत्तरार्धः प्रचलति। पूर्वार्धः वैयाकरण सिद्धांत कौमुद्या प्रथम खंडः द्वितीय खंडश्च। तर्हि पूर्वार्धे वैयाकरण सिद्धांत कौमुद्या पूर्वार्धे किं जातं? वैयाकरण सिद्धांत कौमुद्या पूर्वार्धे तुर्य पंचमाध्यायवर्तिनः प्रत्यया कथ्यन्ते। तुर्य अर्थात् तुर्य शब्दस्य चतुर्थ अर्थः वर्तते। तर्हि अष्टाध्याय्याः चतुर्थे अध्याये अथ च पंचमे अध्याये जे प्रत्यया वर्तन्ते ते प्रत्यया कथिता सन्ति। तर्हि के प्रत्यया वर्तन्ते? जे पूर्वार्धे कथिता सन्ति चतुर्थाध्याय पंचमाध्याय। तर्हि प्रत्ययाः कुत्र कुत्र सन्ति? तर्हि प्रत्ययः इति सूत्रमस्ति अष्टाध्याय्यां। प्रत्ययः इति सूत्रं तृतीयाध्यायस्य प्रथमपादस्य प्रथमं सूत्रमस्ति प्रत्ययः। तर्हि तृतीयाध्यायस्य प्रथमं सूत्रमस्ति, तृतीयाध्यायस्य प्रथमपादस्य द्वितीयं सूत्रमस्ति परश्च। ततः आरभ्य तर्हि प्रत्ययः परश्च इत्यस्य अधिकारः कुत्र पर्यन्तमस्ति? पंचमाध्यायपर्यन्तमस्ति। पंचमाध्यायस्य समाप्तिं यावत् अस्य अधिकारः। तर्हि पंचमाध्यायपर्यन्तं। तर्हि प्रत्ययाः कुत्र कुत्र सन्ति? तृतीयाध्याये, चतुर्थाध्याये, पंचमाध्याये च प्रत्ययाः विवेचिताः सन्ति। तृतीयाध्याये के प्रत्ययाः सन्ति? तृतीयाध्याये धातुम् उद्दिश्य प्रत्ययाः विहिताः सन्ति। धातु इत्यस्य अधिकारः वर्तते, धातु इत्यस्य अधिकारः वर्तते तृतीयाध्याये। तर्हि तृतीयाध्याये धातुम् उद्दिश्य प्रत्ययाः, धातु प्रकृतिम् उद्दिश्य प्रत्ययाः विहिताः वर्तन्ते। ततः परं चतुर्थाध्यायस्य प्रथमं सूत्रमस्ति ज्ञाप प्रातिपदिकात् इति। चतुर्थाध्यायस्य प्रथमपादस्य प्रथमं सूत्रमस्ति। एवमेव चतुर्थाध्यायस्य प्रथमपादस्य द्वितीयं सूत्रमस्ति स्वौजसमौढ षष्ठाभ्यां भिस् शुभ प्रत्ययाः वर्तन्ते। स्वौजसमौढ इति सूत्रं चतुर्थाध्यायस्य प्रथमपादस्य प्रथमं सूत्रमस्ति, द्वितीयं सूत्रमस्ति। प्रथमं सूत्रं ज्ञाप प्रातिपदिकात्, स्वौजसमौढ इति चतुर्थाध्यायस्य प्रथमपादस्य द्वितीयं सूत्रम्। चतुर्थाध्यायस्य तृतीयं सूत्रं किमस्ति? चतुर्थाध्यायस्य प्रथमपादस्य तृतीयं सूत्रमस्ति स्त्रियाम्। स्त्रियाम् इत्यस्य अधिकारः वर्तते। अस्य अधिकारः गच्छति चतुर्थाध्यायस्य प्रथमपादस्य समर्थानां प्रथमादि वा इत्यतः प्राक् अधिकारः वर्तते। मन्ये चतुर्थाध्यायस्य प्रथमपादस्य 82 संख्यात्मकं सूत्रमस्ति तत्र पर्यन्तं तत्र स्यङ् प्रत्ययविधायकं सूत्रमस्ति। अणयोरनारसयोः गुरुपोत्तमयोः स्यङ्गोत्रे तत्र पर्यन्तम् अधिकारः वर्तते स्त्रियाम् इति सूत्रस्य। तर्हि तथा च चतुर्थाध्यायस्य प्रथमपादस्य 70 सूत्रात्मकं 70 संख्यात्मकं सूत्रमस्ति तद्धिताः। पंचमाध्यायस्य अंतिमं यावत् अस्य अधिकारः तद्धिता इत्यस्य अधिकारः। तर्हि चतुर्थाध्यायस्य
प्रथम पादस्य द्वितीयं सूत्रमस्ति द्वितीयं सूत्रमस्ति स्वौजस्मौट् शुभ प्रत्ययः तत्र वर्तन्ते, तथा च स्त्री प्रत्ययः वर्तन्ते, तथा च तद्धित प्रत्ययः वर्तन्ते। चतुर्थाध्याये वर्तन्ते शुभ प्रत्ययः स्त्री प्रत्ययः अथ च तद्धित प्रत्ययः, तथा च पंचमाध्याये तद्धित प्रत्ययः वर्तन्ते। तर्हि वैयाकरण सिद्धांत कौमुद्याः प्रथमे भागे शुभंत प्रकरणं भवद्भिः सर्वैः अधीतं। तर्हि शुभ प्रत्ययाः कुत्र सन्ति? चतुर्थाध्याये। तथा च स्त्री प्रत्यय प्रकरणमपि अधीतं। वैयाकरण सिद्धांत कौमुद्याः प्रथमे भागे स्त्री प्रत्यय प्रकरणं वर्तते। तो स्त्री प्रत्यय प्रकरणम् अधीतं। स्त्री प्रत्ययाः कुत्र सन्ति? चतुर्थाध्यायस्य प्रथमे पादे। अथ च वैयाकरण सिद्धांत कौमुद्याः द्वितीये भागे तद्धित प्रत्ययाः विवेचिताः सन्ति, तद्धित प्रत्ययाः प्रतिपादिताः सन्ति। तर्हि तद्धित प्रत्ययाः अपि अधीताः। तद्धित प्रत्ययाः अष्टाध्याय्यां कुत्र सन्ति? चतुर्थाध्याये अथ च पंचमाध्याये। तर्हि प्रथमा वैयाकरण सिद्धांत कौमुद्याः प्रथमे भागे द्वितीये भागे च किम् अधीतवन्तः? वैयाकरण सिद्धांत कौमुद्याः प्रथमे भागे द्वितीये भागे चतुर्थ पंचमाध्यायवर्तिनः ये प्रत्ययाः सन्ति ते प्रत्ययाः कथिताः सन्ति, विवेचिताः सन्ति, प्रतिपादिताः सन्ति। चतुर्थाध्यायवर्तिनः प्रत्ययाः पंचमाध्यायवर्तिनः प्रत्ययाः भवद्भिः पठिताः, भवद्भिः अधीताः। इदानीं तृतीयाध्यायवर्तिनः ये प्रत्ययाः तर्हि तिङन्त प्रत्ययाः अथ च वैयाकरण सिद्धांत कौमुद्याः तृतीये भागे तिङन्त प्रकरणं वर्तते। तर्हि तिङन्त प्रकरणं वर्तते। तर्हि तृतीयाध्यायस्य प्रथमे पादे। तथा च कृत प्रत्ययाः वैयाकरण सिद्धांत कौमुद्याः चतुर्थे भागे विवेचिताः सन्ति कृत प्रत्ययाः। तर्हि कृत प्रत्ययाः चतुर्थे भागे। कृत प्रत्ययाः अपि कुत्र सन्ति? कृत प्रत्ययाः अपि धातुम् उद्दिश्य प्रत्ययाः भवन्ति। धातु प्रकृतिका प्रत्ययाः कृत प्रत्ययाः, धातु प्रकृतिका प्रत्ययाः तिङ् प्रत्ययाः। अतः तिङ् प्रत्ययाः कृत प्रत्ययाश्च इदानीं कथ्यन्ते। तत्रादौ तिङ् प्रत्ययाः कथ्यन्ते। तदेव दीक्षितः लिखति मंगलाचरणे कि पूर्वार्धे कथितास्तुर्य पंचमाध्यायवर्तिनः प्रत्ययाः कथिताः। पूर्वार्धे वैयाकरण सिद्धांत कौमुद्याः प्रथमे भागे द्वितीये भागे तुर्य अर्थात चतुर्थ पंचमाध्यायवर्तिनः प्रत्ययाः कथिताः। अथ एतदनन्तरं प्रथमभागात् द्वितीयभागात् अनन्तरं वैयाकरण सिद्धांत कौमुद्याः प्रथमभागात् द्वितीयभागात् अनन्तरम् अथ इत्यर्थः अस्ति। तर्हि प्रत्ययाः अथ कथ्यन्ते तृतीयाध्यायगोचराः। तृतीयाध्यायस्था प्रत्ययाः इदानीं कथ्यन्ते इति मंगलाचरणं। मंगलाचरणस्य भावः मया अद्य पाठितः भवतु नाम। अत्रैव मंगलाचरणस्य अध्ययनं भवेत्। पुनः अग्रिमायां कक्षायाम् अग्रिमं पाठमादाय आगमिष्यामः। नमो नमः।